नमः एकदन्ताय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्ति प्रचोदयात् एकदन्तं चतुर्हस्तं वासमङ्गलधारणं तथां च प्रथमं हार्दनिर्भाणं मूषिकध्वजं रक्तं लम्बोदरं शूर्पकर्णं रक्तमासनं रक्तगन्धानुक्ताङ्गं रक्तपुष्पैः सुभूषितं भक्तानुकम्पिनं देवं जगत्कारणमुचितम् आविद्भवतं च दृश्याधौ प्रकृतेः वृषात्मनम् एवं ध्यायेत् नित्यं स योगी योगिनः वरः नमो गणपतये नमो गणपतये नमः प्रमथपतये नमस्ते लम्बोदराय एकदन्ताय विघ्नासने शिवसुताय वरदमुहूर्तये नमः एतद्धर्मणशीर्षं योधीते सब्रह्मपूजाय कल्पते सर्वतः सुखमेते सर्वविघ्नैर्नबाध्यते स पञ्चमहापापात्रोचिते सायमदीयानो पापं नास्ति व्रतदीयानो रात्रिकृतं पापं नास्ति सायं प्रातः प्राञ्जानो आपापो भवति सर्वत्र आदियज्ञो भवति धर्मार्थकाममोक्षं च विन्दति इहमतप्रदेशमधिष्ठान् ध्येयं यो यदि महाधात्मम् गणपते नमो नमः श्रीसिद्धिविनायक नमो नमः अष्टविनायक नमो नमः गणपति बाप्पा मोरया ॐ गणपते नमो नमः श्रीसिद्धिविनायक नमो नमः अष्टविनायक नमो नमः गणपति बाप्पा मोरया। महाराज